हत्वा त्वां निहनिष्यामि देवान् कपटपण्डितान् ये नारीं पुरतः कृत्वा जेतुमिच्छन्ति मां शठाः। देवी उवाच, मा गर्वं कुरो मन्दात्मं, तिष्ठत्तिष्ठ रणाङ्गणे, करिष्यामि निरातङ्कान् हत्वा त्वां सुरसत्तमान्। पीत्वाद्य माधवीं मिष्टां शातयामि रणे धम, देवानां दुःखदं पापं मुनीनां भयकारकं। व्यासोवाच, इत्युक्त्वा चषकं हैमं गृहीत्वा सुरयायुधं, पपौ पुनः पुनः क्रोधात् धन्तुकामामहासुरम्। पीत्वा द्राक्षासवं मिष्टं शूलमादाय सत्वरा, दुद्रावदानवं देवी हर्षयन् देवतागणान्। देवास्तां तुष्टुवप्रेम्णा चक्रुकुसुमवर्षणं, जय जीवेति ते प्रोचोर्धुन्धुभेनाञ्च निःस्वनैः। ऋषयः सिद्धगन्धर्वाः पिशाचोरगचारणाः, किन्नरा प्रेक्ष्य सङ्ग्रामं मुदिता गगने स्थिताः। सोऽपि नानाविधान् देहान् कृत्वा कृत्वा पुनः पुनः, मायामयाञ्जगाणाजौ देवीं कपटपण्डितः। चण्डिकापि च तं पापं त्रिशूलेन बलाद्धृति ताडयामास तीक्ष्णेन क्रोधादरुणलोचना। ताडितोऽसौ पपातोर्व्यां मूर्च्छामापमुहूर्तकम्, पुनरुत्थाय चामुण्डां पद्भ्यां वेगादताडयत्। विनिहत्य पदाघातैर्जहास च मुहुर्मुहुरुरावदारुणं शब्दं देवानां भयकारकम्। ततो देवी सहस्रारं सुनाभं चक्रमुत्तमं, करे कृत्वा जगादोच्चैः संस्थितं महिषासुरम्। पश्य चक्रं मदान्धाद्य तव कण्ठनिकृतनं, कण्ठनिकृन्तनं क्षणमात्रं स्थिरो भूत्वा यमालोकं रजाधुना। इत्युक्त्वा दारुणं चक्रं मुमोच जगदम्बिका, शिरश्चिन्नं रताङ्गेन दानवस्य तदारणे। शुश्रावरुधिरं चोष्णं कण्ठनालाद्गिरेर्यथा, गौरिकाद्यरुणं प्रौढं प्रवाहमिव नैर्झरम्। कबन्धस्तस्य दैत्यस्य भ्रमन् वै पतितक्षितौ, जयशब्दश्च देवानां बभूव सुखवर्धनः। सिंहस्त्वती बलस्तत्र पलायनपरानथ, दानवान् भक्षयामास
क्षुधार्त इव संगरे मृते च महिषे क्रूरे दानव भय पीडिताः मृतशेषाश्च ये केचित् पातालं ते युयुर्नृप आनन्दं परमं जग्मोर्देवास्तस्मिन्निपातिते मुनयो मानवाश्चैव ये चान्ये साधवक्षितौ चण्डिकापीरणं त्यक्त्वा शुभे देशे तसंस्थिता देवास्तत्र ययुः शीघ्रं स्तोतुकामासुखप्रदाम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे महिषासुरवधो नामाष्टदशोऽध्यायः अथैकोनविंशोऽध्यायः व्यासोवाच अथ प्रमोदिताः सर्वे देवा इन्द्रपुरोगमाः महिषं निहतं दृष्ट्वा तुष्टवोर्जगदम्बिकां देवा ऊचुः ब्रह्मा सृजत्यवति विष्णुरिदं महेशः शक्त्या तवैव हरते ननु चान्तकाले ईशानतेऽपि च भवन्ति तया विहीनास्तस्मात्त्वमेव जगतः स्थितिनाशकर्त्री कीर्तिर्मतिस्मृतिगतिकरुणादया त्वं श्रद्धा धृतिश्च वसुधा कमला जपा च पुष्टि कलात विजया गिरिजा जया त्वं तुष्टिप्रमा त्वमसि बुद्धिरुमा रमा च विद्याक्षमा जगति कान्तिरपीह मेधा सर्वं त्वमेव विदिता भुवनत्रयेऽस्मिन् आभिर्विना तव तु शक्ति भिराशु कर्तुं को वक्षमसकललोकनिवासभूमे त्वं धारणा ननु न चेदसि कूर्मणागौ दर्तुं क्षमौ कतमिलामपितौ भवेताम्।